रामो राजमणिः सदा विजयते रामं रमेशं भजे। रामेणाभिहता निशाचरचमु रामाय तस्मै नमः। अये रामभक्तिभावभरिताः प्रियाः दर्शकाः, वार्तावल्याः अभिनवे रमणीये राममये च एतस्मिन् अंके सस्वागतं प्रणमामि। इयमहमस्मि लता। श्रीरामगुणग्राहिणः अनुग्रहे सदा रममाणाः अयि प्रियप्रेक्षकाः, अत्र अयोध्याधाम्नि श्रीरामजन्मभूम्याम् अत्र आगताः वयं भवतः सर्वानपि अभिवादये। एषः अहं गवीशद्विवेदी। गवीश, सरयूनद्याः तटे वयम् उपस्थिताः रामम् एव मानसे बहिरपि साक्षात् कुर्मः इति प्रतिभाति। सत्यं, यतः वयं सर्वेपि राममयाः भवितुम् इच्छामः। साधु, श्रीराम मन्दिरे तदीय रमणीय विग्रहस्य प्राणप्रतिष्ठा विषये तु मन्ये सर्वे ध्यायन्ति एव। अथ श्रीरामवद्गुणाः सर्वेषु भवेयुः, तदर्थं सुभाषितानि अपि अस्मान् सततं प्रेरयन्ति। तेषु एव सुभाषितेषु गुणग्रहण स्वभावस्य प्रतिपादकं किमस्ति अद्यतनं सुभाषितम् इति शृणुमः। यस्य कृत्यं न विघ्नन्ते शीतमुष्णं भयं रतिः समृद्धेरसमृद्धिर्वा स वै पंडित उच्यते। सर्दी गर्मी, भय अनुराग, संपत्ति अथवा दरिद्रता जिनके कार्य में विघ्न नहीं डालते, वह ही पंडित या ज्ञानी कहा जाता है। Only the one whose work is not hampered by cold or heat, fear or affection, wealth or poverty is called a scholar or a knowledgeable person. शोभनं सुभाषितं लते गुणस्वरूपं साक्षात् श्रीरामं वयम् इह अनुभवन्तः स्मः अयोध्यायाम्। न केवलं वयमेव गवीश, मन्ये सकले अपि भारते श्रीरामस्य विग्रहस्य प्राणप्रतिष्ठामालक्ष्य समेषां हि स्यात् तथा एव अनुभवः। भवतु, एतदेवालक्ष्य देशे अपि च विदेशेषु किं किं जायमानमस्ति विशिष्टम् इति प्रस्तोतुं सिद्धाः वयम्। एतदर्थमेव सम्प्रति पश्यामः जागतिकाः साप्ताहिकीः प्रवाहिवार्ताः। तमिलनाडु राज्ये प्रधानमन्त्री तिरुचिरापल्ली स्थिते श्रीरंगनाथ स्वामी मन्दिरे आयोजिते कार्यक्रमे भागं गृहीतवान्। तत्र मन्दिरे विद्वद्भिः प्रस्तुतं कम्ब रामायणपरं छन्दोगानमपि श्रुतवान्। एतस्मिन् मन्दिरे 8 पारम्परिकमण्डलीभिः संस्कृत, अवधी, कश्मीरी, गुरुमुखी, असमिया, बांग्ला, मैथिली, गुजराती इत्यादि भाषासु श्रीरामकथायाः अयोध्या प्रत्यागमन प्रसंगाः वर्णिताः। प्रधानमंत्री नरेंद्र मोदी चेन्नई नगरे खेलो इंडिया यूथ गेम्स इति क्रीडानाम् अग्निशलाका स्थापन पुरस्सरम् आधिकारिकं शुभारम्भं कृतवान्। प्रथमं तावत् एताः क्रीडाः दक्षिणभारते आयोज्यन्ते। ध्येयं यत् एताः स्पर्धाः जनवरी मासस्य 31 दिनाङ्कं यावत् तमिलनाडु राज्यस्य चेन्नई, मदुरै, त्रिची, कोयम्बटूर इति 4 स्थलेषु खेलिष्यन्ते। राष्ट्रपति पदासीना द्रौपदी मुर्मुः गुवाहाटी नगरस्य तुरा स्थलीये पीए संगमा क्रीडाङ्गणे मेघालय क्रीडानां शुभारम्भं कृतवती। अत्र सांस्कृतिक कार्यक्रमगताः प्रस्तुतयः जनानां कृते विशेषाकर्षणभूताः आसन्। युगांडा देशस्य राजधान्यां कम्पाला इत्यत्र आयोजितं द्विदिवसीय 19 समूह निरपेक्षान्दोलन शिखर सम्मेलनं यत् वैश्विक समृद्धि सहयोग समेधने केन्द्रितमासीत्। सम्मेलने भारतीय प्रतिनिधिमण्डलस्य नेतृत्वं विदेशमन्त्री डॉ एस जयशंकरः निभालितवान्। अयोध्यानगर्यां प्राणप्रतिष्ठा महोत्सवस्य अन्तर्गतं जनवरी मासस्य 16 दिनाङ्कतः आरब्धेषु 7 दिनात्मकेषु अनुष्ठानेषु प्रायश्चित्त, कर्मकुटी, तीर्थपूजन, जलयात्रा, जलाधिवास, पुष्पाधिवासादीनि आचर्यैः सम्पाद्यमानानि सन्ति। भगवतः श्रीरामस्य बालस्वरूपस्य रामलला इत्येतस्य प्राणप्रतिष्ठामालक्ष्य न केवलं देशे प्रत्युत सम्पूर्णे अपि जगति महान् उत्साहः अस्ति। ऑस्ट्रेलिया देशस्य पश्चिमवर्ती स्थले हिन्दुसमाजे अपि अयोध्यातः समानीतस्य अक्षतकलशस्य शोभायात्रा दृष्टिङ्गता। अयोध्यानगर्यां भव्ये दिव्ये च प्रभोः श्रीराममन्दिरे श्रीरामस्य बालस्वरूपस्य रामलला इत्येतस्य प्राणप्रतिष्ठा समारोहमालक्ष्य जगद्गुरु वासुदेवाचार्यः, स्वामी विद्याभास्करवर्यः, स्वामी नारायण सम्प्रदाय सम्बद्धः महामहोपाध्यायः स्वामी भद्रेशदासः च प्रसन्नतां प्रकटितवन्तौ। दृष्टाः अस्माभिः प्रवाहिवार्ताः, यत्र ज्ञातं यत् अयोध्यायां प्राणप्रतिष्ठायाः पूर्वम् अनेकानि अनुष्ठानानि जायमानानि सन्ति।
सत्यमेव वदति। अयोध्यायां प्राणप्रतिष्ठायाः पूर्वं किं विधानि तत्र अनुष्ठानानि आयोज्यमानानि सन्ति, कथं च अस्ति भावभक्तिसम्पूरितम् अत्र वातावरणम् इति जानीमः अधुना एतेन वृत्तविशेषेण। भगवतः श्रीरामस्य अयोध्या नगरी सरयू नदी अयोध्यावासिनः अयोध्या नगर्यां स्थितानि संस्कृत गुरुकुलानि संस्कृत महाविद्यालयाः मठ मन्दिराणि प्रायः सर्वेपि अत्यन्तम् उत्साहिनः सन्ति, यतः भगवतः श्रीरामस्य बालस्वरूपस्य पुनः प्रतिष्ठा अत्र अयोध्याधाम्नि जायमाना अस्ति। अयोध्या नगरी दिव्या भव्या च या हि वर्तते मर्यादा पुरुषोत्तमस्य भगवतः श्रीरामचन्द्रस्य जन्मभूमिः। कोसल नाम्ना अपि वाङ्मये प्रकीर्तिता अस्ति महर्षि वाल्मीकिना। प्राचीन काल में अयोध्या नगरी कैसी थी, इसका वर्णन खुद महर्षि वाल्मीकि जी ने विस्तार से किया है। उन्होंने लिखा है, कोसलो नाम मुदितः भीतो जनपदो महान निविष्ट सरयू तीरे प्रभुत धन धान्यवान। श्रीराम जन्मभूमौ वर्षाणाम् अनन्तरं श्रीराम विग्रहस्य पुनः प्रतिष्ठापनपरः संयोगः संवृत्तः इत्यनेन कस्य चेतः न रञ्जितं भवेत्। अत्र श्रीमदयोध्याधाम तदर्थम् अस्ति सिद्धं सज्जितं च। दिवा भवतु रात्रिः वा देदीप्यमानम् अस्ति एतत् श्रीरामधाम। संस्कृताचार्याः विद्यार्थिनः अयोध्यावासिनः सर्वेऽपि सन्ति आह्लादिताः। राममयी अस्ति अयोध्या, प्रतीक्षाकालः च शनैः शनैः अस्ति समाप्यमानः। श्रद्धालूनां कृते अत्र चिकित्सा व्यवस्था अस्ति। देशस्य अनेकेभ्यः चिकित्सालयेभ्यः चिकित्सकाः रामभक्तानां सेवायै अहोरात्रम् अयोध्यायां सिद्धाः सन्ति। छत्तीसगढ़ रायपुर क्षेत्र पौराणिक काल से प्रभु श्रीराम जी का ननिहाल कहा जाता है, तो हमें बहुत खुशी है। हम खुद को बहुत खुशनसीब समझते हैं कि प्रभु श्रीराम जी की कृपा और आशीर्वाद हमारे ऊपर है, संजीवनी के ऊपर है, और हम ननिहाल से आए हैं और यहाँ पे राम भक्तों की सेवा करने के लिए इस प्रकार से हमें आमंत्रित किया गया है। कार्यक्रमाय आगतेभ्यः आगम्यमानेभ्यः च प्रायः 5,000 साधुभ्यः तीर्थक्षेत्रपुरं नाम्ना षण्नगरयुता उपनगरी निर्मिता अस्ति। अयोध्या जी में तीर्थ क्षेत्रपुरम लगभग 45 एकड़ जमीन पर बसाया गया है। टीन की सिटी बसाई गई है, जिसमें 4,000 पूज्य संतों के आवास की व्यवस्था की गई है। भगवतः श्रीरामस्य आगमनम् अनेकेषां स्वप्नपूर्तिः इव अस्ति, अतः सर्वत्र उल्लासमयं वातावरणम् अस्ति। दुन्दुभिर्मृदङ्गैश्च वीणाभिः पणवैस्तथा नादितां भृशमत्यर्थं पृथिव्यां तामनुत्तमाम्। चिरकालं यावत् प्रतीक्षां कृत्वा अत्र अयोध्यायां श्रीरामस्य बालस्वरूपस्य पुनः प्रतिष्ठा जायमाना अस्ति। एतस्मिन् अवसरे सर्वेपि अयोध्यावासिनः, सर्वेपि जनाः, न केवलम् अयोध्यावासिनः अथ समग्र देशस्य विश्वस्य अपि जनाः ये खलु रामभक्ताः सन्ति, ते अत्र आगत्य स्वकीयाम् अर्चनां भगवते श्रीरामाय समर्पयन्तः सन्ति। छायांकनकारेण मोर मुकुटेन सह अहं गवीश द्विवेदी, डीडी न्यूज़ अयोध्यातः।
दर्शकाः यथा शिवम् आश्रित्य ख्याता अस्ति काशी विद्वत्सु, मन्ये तथैव रामम् आधृत्य अयोध्या अपि सुविख्याता। यतो हि अत्र न केवलं भक्तिसरित् एव प्रवहति, प्रत्युत गुरोः वसिष्ठस्य भूमिः ज्ञानधारा प्रपूरिता अपि। सत्यमेव, एतस्याम् एव अयोध्यायां निवसन्ति श्रीरामभक्ताः जगद्गुरु रामानन्दाचार्य पदभाजः, विद्याभास्करोपाध्यायः, स्वामी वासुदेवाचार्यवर्यः। एतैः एव विद्वद्भिः श्रीरामभक्तैः सह संवादं साधितवान् अस्मदीय वाहिन्यामेव कार्यरतः वरिष्ठः हिंदी प्रवाचकः अजय मिश्र वर्यः। इस विशेष वार्तावली प्रस्तुति में आप सभी का स्वागत है। मैं हूं अजय मिश्र। भगवान श्री राम तो सभी के हैं और भगवान श्री राम भारत की संस्कृति संस्कार से प्रत्यक्ष तौर पर जुड़े हुए हैं, एक तरह से प्रतीक भी हैं। लेकिन संस्कृति और संस्कार जो है उसका मूल हमारी भाषा जो कि संस्कृत है उससे जुड़ी हुई है। और इस वक्त पीठाधीश्वर श्री कौशलेश सदन जी जो कि अयोध्या धाम में ही विराजे हैं इस समय, और हमारा सौभाग्य है कि इस वक्त हम इनके चरणों में बैठे हैं। श्री राम जन्मभूमि की प्रतिष्ठा, प्राण प्रतिष्ठा के बारे में हमारे संस्कृत के दर्शकों को अपने विचार कृपया हमारे सामने रखें महाराज जी। श्रीरामः शरणं समस्त जगतां, रामं विना का गतिः। रामेण प्रतिहन्यते कलिमलं, रामाय कार्यं नमः। रामात् त्रस्यति काल भीम भुजगो, रामस्य सर्वं वशे। रामे भक्तिरखण्डिता भवतु मे, रामत्वमेवाश्रयः। भगवतो रामचन्द्रस्य प्राणप्रतिष्ठापनकर्मणः समेषां जनानां प्रतिष्ठापनं भविष्यति। भारतीय सनातन धर्मस्य पुनः प्रतिष्ठापनं भविष्यति। भारतं सनातन राष्ट्रमस्ति इत्येतदपि ख्यातं भविष्यति। इदमेव परमं तत्त्वमस्ति भगवतो प्रतिष्ठापनकर्मणः। अतः सर्वैः सर्वं शक्यते भगवतो रामचन्द्रस्य प्रतिष्ठापनेन। भगवान् सूर्यवंशे अवततः। सूर्यस्य 12 नामानि सन्ति, 12 रूपाणि। माघमासे तु सूर्यो वै फाल्गुने मासे यमो भाद्रः, ईशे सुवर्णरेताश्च, कार्तिके च दिवाकरः। मार्गशीर्षे तपेन् मित्रः, पौषे विष्णुनाथः। पुरुषस्त्वधिके मासे, मासाधिक्येषु कल्पयेत्। इत्येते द्वादशादित्याः काश्यपेयाः प्रकीर्तिताः। काश्यपेयाः द्वादशादित्याः प्रकीर्तिताः सन्ति, ख्याताः सन्ति। 12 रूपेण सूर्यो विद्यते। अतएव सूर्यान्तर्यामित्वेन यः तिष्ठति परमात्मा नारायणः, तस्य यज्ञपदेन 12 नाम उल्लिखितमस्ति। विष्णुसहस्रनाम्नि यज्ञपतिः भगवतो यो वै विष्णुः। अतः 12 संख्यया नामो विद्यते। यज्ञो वै विष्णुः इति न्यायात् यज्ञो, यज्ञपतिः, यज्वा, यज्ञाङ्गो, यज्ञवाहनः, यज्ञभृद्, यज्ञकृत्, यज्ञी, यज्ञभुग्, यज्ञसाधनः, यज्ञान्। पश्चान्नाम विद्यते अन्नमन्नाद एव च इति। परञ्च यज्ञनाम्ना 12 संख्यया उल्लेखो विद्यते। अनेन इदं ज्ञायते यद् 12 कलाः सन्ति सूर्यस्य,
अतः द्वादशकलायामेव सर्वं सम्पन्नं भवति, सर्वं समञ्जसं भवति। एवं रीत्या ये मूढ़ाः सन्ति ते इत्थं जल्पन्ति यत् रामः नैव पूर्णावतारः, कृष्णः पूर्णावतारः। द्वादशकलास्वेव भगवान् श्रीरामः पूर्णो भवति। चन्द्रवंशे अवतरितत्वात् कृष्णः षोडशसु कलासु पूर्णो भवति। सूर्यवंशे जन्मकारणात् अवतारकारणात् भगवान् रामः द्वादशकलायामेव सुप्रतिष्ठितो भवति, पूर्णो भवति। एवमस्ति। अतः यज्ञेन सर्वं लभ्यते सर्वैः। यज्ञैः प्रजाः सृष्ट्वा पुरोवाच प्रजापतिम् सः यज्ञाः प्रजाः सृष्ट्वा इत्यपि पाठः क्वचित् लभ्यते। यज्ञेन सर्वं लभ्यते। यज्ञात्मकं निखिलमपि जीवनं भवति। यदानीं भोजनं तदानीमपि यज्ञ एव भवति। यज्ञकुण्डत्वेन उदरं भवति। एवं श्रुक्रूपेण हस्तवर्णनं भवति। अतः गोविन्दाय नमः, गोविन्दाय नमः इति प्रत्येकग्राहणम् आहुतिर्विद्यते। एवं रूपेण यदानीं परीक्षार्थी लिखति पुस्तिकायाम्, उत्तरपुस्तिकायां वा, तदानीम् उत्तरपुस्तिका एव कुण्डस्वरूपेण भवति। लेखने श्रुवा-रूपेण भवति। एकैकशब्दस्य रचनम्, एकैकशब्दस्य लेखनमेव आहुतिः भवति। यदानीं कृषकः बीजं वपति क्षेत्रे, तदानीं कृषकः यज्ञं भवति। क्षेत्रञ्च कुण्डरूपेण भवति। क्षेत्र तु श्रुवा-रूपेण भवति। एवमेव यदानीं स्थाल्यां पचति, स्थाल्यां तण्डुलादिकं स्थापयति, तदानीं स्थाली एव कुण्डरूपेण भवति। यदानीं भोजन्यां, भोजनी थाली इति हिंदी, भोजन्यां स्थापयति व्यञ्जनानि, तदानीं भोजनी कुण्डस्वरूपेण भवति। व्यञ्जनादिकानि यानि सन्ति तानि भूतिस्वरूपेण। यदानीं भोजनं करोति कुण्ड भवति। यदानीं मृत्युर्भवति पुरुषस्य, स्त्रियो वा नपुंसकस्यापि वा मृत्युर्भवति, तदानीं यज्ञमण्डपत्वेन श्मशान घट्टो भवति। यज्ञ चिता भवति। इदं शरीरं भवति। असौ स्वर्गाय लोकाय इत्येष मन्त्रो भवति। रूपेण यज्ञात्मकं जगत् विद्यते। यज्ञेन भगवान् रामः अवततार। यज्ञमाध्यमेन भगवतो रामस्य जन्म, रामस्य अवतारः। यज्ञकारण भूतत्वं, यज्ञे कारणतावच्छेदको धर्मः विद्यते भगवतो रामचन्द्रस्य अवतार कालाय अवताराय वा। अतः यज्ञेन भवति यथा तथैव भगवता रामेण सर्वं भवति। भगवतो रामचन्द्रस्य निष्ठा सर्वं लप्स्यते सर्वैः इत्यपि सिद्धान्त भवति। महाराज जी, अयोध्या में जो इस वक्त परिस्थिति है कैसे परिभाषित करेंगे संस्कृत भाषा में, और भगवान श्री राम की प्रतिष्ठा से आपके हिसाब से कौन सबसे ज्यादा प्रसन्न होगा? इस वक्त परिस्थिति है प्रमुदिताः भविष्यन्ति, देव्यश्च प्रमुदिताः भविष्यन्ति, अंतरिक्षचराः प्रमुदिताः भविष्यन्ति, स्वर्गस्थाः अपि प्रमुदिताः भविष्यन्ति। जनाः भूतलस्थिताः भविष्यन्ति, प्रसन्नो भविष्यति। दुर्गे द्वार रामचन्द्रस्य द्वारपालत्वेन अपि विद्यते। अयोध्यायाः रक्षकत्वेन विद्यते। एवं भूतो हनुमान् प्रसन्नो भविष्यति। वयं प्रसन्नाः भविष्यामः सर्वे आन्दोलनकारिणः सर्वथा अधिकं सर्वतोप्यधिकं प्रसन्नाः भविष्यामः
वयं सर्वे आन्दोलनकारिणः ये इदानीम् अवशिष्टाः नैव मृत्युमुखं प्राप्ताः एतावता एवं भूताः मादृशाः सर्वे आन्दोलनकारिणः प्रसन्नाः भविष्यन्ति, सर्वे प्रसन्नाः भविष्यन्ति। गुरु जी, एक अंतिम प्रश्न ये कि विश्व गुरु अगर हम भारत को समझने का प्रयास करें तो विश्व, जैसा कि आपने बताया, विष्णु सहस्त्र नाम में प्रथम नाम भगवान विष्णु का विश्व ही है और तीनों लोक को विश्व मानते हैं। तो उस नजरिए से या उस दृष्टि से हम देखें तो भारत के अलावा ऐसा कोई देश दिखता ही नहीं जो विश्व गुरु है, जो इस तत्व को समझता है। सब लोग कहते हैं विश्व गुरु कैसे होगा कैसे होगा, हमें तो लगता है विश्व गुरु है ही विद्यमान। विश्वगुरुस्तु विद्यते एव भारतवर्ष देशः यत्र नूनं गूढ़लिंगम ब्रह्म नृत्यति गोपवेशः एवं भूतो भारतवर्ष देशः विश्वगुरु विद्यते एव। गुशब्दस्तुन्धकार स्यात् ऋशब्दस्तन्निरोधकः अंधकार निरोधित्वात् गुरुरित्य विधीयते। अतएव एतद्देश प्रसूतस्य सकाशादग्रजन्मनः स्वं स्वं चरित्रं शिक्षेरन् पृथिव्यां सर्वमानवाः। यदि पृथिव्यां सर्वे मानवाः स्वं स्वं चरित्रं शिक्षेरन् तर्हि शिक्षकः कः, गुरुः कः? भारतवर्षदेशः। अहो श्रीराममयं रमणीयं च सर्वम् आलक्षितम्। वस्तुतः आचार्यस्य गभीरया ललितया संस्कृतया च वाचा कः न स्यात् प्रभावितः। धन्या अस्ति एषा श्रीरामचन्द्रस्य जन्मभूमिः, धन्यं च अस्ति आचार्यस्य वैदुष्यम् अपि। नूनमेव धन्या अस्ति श्रीराम जन्मभूमिः, यत्र संस्कृतवचनानि अपि स्तवनसदृशानि प्रतिभान्ति। एतानि स्तवनसदृशानि संस्कृतस्तोत्राणि प्रस्तोतुमेव अस्माभिः अत्र उपकल्पिता अस्ति संगीतमयी संस्कृतनिर्झरी। आम्, तर्हि वार्तावली दर्शकाः संस्कृतायां संगीतनिर्झर्यां रामस्तव स्तोत्रविशेषम् अत्र एतं प्रस्तोतुं वयं सिद्धाः, यत् श्रुत्वा भवन्तः अपि भविष्यन्ति राममयाः। अवधनगर्यां प्राणप्रतिष्ठा, अवधनगर्यां प्राणप्रतिष्ठा रघुवीरस्य वै भविता। निमन्त्रणमिदं स्वीकुर्वन्तु सर्वरयोध्या गन्तव्या। निमन्त्रणमिदं स्वीकुर्वन्तु सर्वरयोध्या गन्तव्या। जय बजरंगबली हनुमन् वन्दे मातरं, जय श्रीराम। जय बजरंगबली हनुमन् वन्दे मातरं, जय श्रीराम। प्राप्ति हेतुना मन्दिरस्य वै बहुवारं संघर्षोऽभूत्। प्राप्ति हेतुना मन्दिरस्य वै बहुवारं संघर्षोऽभूत्। राम भक्त बलिदान कारणात् मन्दिर पूर्तिः सञ्जाता। सोल्लासं सोत्साहम् अधुना, सोल्लासं सोत्साहम् अधुना प्राणप्रतिष्ठां कुर्याम। निमन्त्रणमिदं स्वीकुर्वन्तु सर्वरयोध्या गन्तव्या। निमन्त्रणमिदं स्वीकुर्वन्तु सर्वरयोध्या गन्तव्या। पौष शुक्ल पक्ष द्वादश्यां प्राणप्रतिष्ठा भविष्यति। पौष शुक्ल पक्ष द्वादश्यां प्राणप्रतिष्ठा भविष्यति। ग्रामे नगरे कीर्तन भजने गृहं दीपितं भविष्यति। भव्य मंदिर प्रतिष्ठापना, भव्य मंदिर प्रतिष्ठापना वचन पालनस्य चिह्नम्। निमन्त्रणमिदं स्वीकुर्वन्तु सर्वरयोध्या गन्तव्या। निमन्त्रणमिदं स्वीकुर्वन्तु सर्वरयोध्या गन्तव्या। अहो सुमधुरं स्तोत्रमेतत्। दर्शकाः भवन्तः जानन्ति एव
यत् जनवरी मासस्य 22 दिनाङ्के अयोध्या पुनरपि सिद्धा स्यात् ऐतिहासिकी नगरी। सत्यं यतः हि अत्र श्रीराम विग्रहस्य प्राणप्रतिष्ठापरः कार्यक्रमः प्रधानमन्त्रिणः नरेन्द्रमोदिनः सान्निध्ये आयोज्येत इत्यपि सर्वैः विदितमेव। एतेन सूचनेन सहैव एतस्य अङ्कस्य अवसानमपि संसूचयामः। तावत् राममहिमानं स्मरन्तः स्मारयन्तः च अत्रैव विरमामः पुनराङ्क प्रस्तुत्यर्थम्। अमोघं दर्शनं राम अमोघस्तव संस्तवः अमोघास्ते भविष्यन्ति भक्तिमन्तो नरा भुवि। नमो नमः। ग्रामे ग्रामे मठे मन्दिरे सर्वे सङ्घटनीयाः। ग्रामे ग्रामे मठे मन्दिरे सर्वे सङ्घटनीयाः। प्रभुरामस्य प्राणप्रतिष्ठा सर्वजनेन हि द्रष्टव्या। श्रीरामस्य प्रथमार्तिक्यम् सर्वैः सम्भूय गातव्यम्। निमन्त्रणमिदं स्वीकुर्वन्तु सर्वरयोध्या गन्तव्या। निमन्त्रणमिदं स्वीकुर्वन्तु सर्वरयोध्या गन्तव्या। अवधिनगर्यां प्राणप्रतिष्ठा। अवधिनगर्यां प्राणप्रतिष्ठा रघुवीरस्य वै भविता। निमन्त्रणमिदं स्वीकुर्वन्तु सर्वरयोध्या गन्तव्या। निमन्त्रणमिदं स्वीकुर्वन्तु सर्वरयोध्या गन्तव्या। जय बजरङ्गबली हनुमन् वन्दे मातरं जय श्रीराम। जय बजरङ्गबली हनुमन् वन्दे मातरं जय श्रीराम। जय बजरङ्गबली हनुमन् वन्दे मातरं जय श्रीराम। आप देख रहे हैं डीडी कश्मीर, एहसास कश्मीर का।